ಸೋಮೇಶ್ವರದ ಪುರಾಣ ಬೊಕ್ಕ ಇತಿಹಾಸ ಪ್ರಸಿದ್ಧ ಮಾಗಣೆ ದೇವಸ್ಥಾನ ಶ್ರೀ ಸೋಮನಾಥ ದೇವಸ್ಥಾನದ ನಾಗಬನಟ್ಲ ನಾಗರ ಪಂಚಮಿದ ವಿಶೇಷ ಪೂಜಾ ಸೇವೆನು ಭಕ್ತ ಬಂಧುಲು ಅಂಗಾರೆ ಕಾಣೆ ನಡಪಾಯಿರು. ಸುಬ್ರಹ್ಮಣ್ಯ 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 ಕುಕ್ಕೆ ಸುಬ್ರಹ್ಮಣ್ಯ. ಪ್ರಾರ್ಥನೆಯ ಮಾಡು. ನಾಗರಾಜಾಯ ನಮಃ. ಫಲೋದಕಸ್ಥಾनं ಸಮರ್ಪಯಾಮಿ. ಫಲಸ್ಥಾನಾನन्तरे शुद्धोदकस्थानमहं करिष्ये. तच्छं यो अरुणीमहे गातुं यज्ञाय गातुं यज्ञपदे दैवी स्वस्त्रस्वत्कर्मान्तेभ्यः कूटं निगातपेटं सुन्नो चतुष्पदे. ॐ शान्ति शान्ति शान्तिः. शुद्धोदकस्थानं समर्पयामि. गं दध्वारान्ध्रादर्शां नित्यभक्ताङ्ग्रीजिनीं ईश्वरीं सर्वभूतानां धाम्योपक्वेश्वरीं गन्धं समर्पयामि. हर्षदत्तात्तदप्रेमी हर्षमन्त्रोद्रकावरणकृष्णर्षदा आयनेते परायणी गुरुवारों दोषिणी तदा सुमटीकाणि सत्रकायमे सुवर्णमुखं समर्पयामि. रक्षकरयन्दानागराजो देवता ॐ हृदयं नमः. भगवान् सर्वाक्षिणाग्रदेवता प्रीयतां तत्सद् ब्रह्मार्पणं भवतु. कञ्चासहित नागधन्विर सेवाराधन भगवान् सर्वात्म श्री नागराज देवता प्रीयतां तत्सद् ब्रह्मार्पणं भवतु. ಪೇರು ಬೊಂಡ ಒಪ್ಯಾದು ನಾಗಗು ತಾನು ತಂಬಿಲ ಸೇವೆದ ಪೂಜೆನ್ ಸಂದಾಯರು. ಸುಬ್ರಹ್ಮಣ್ಯ ಕುಕ್ಕೆ ಸುಬ್ರಹ್ಮಣ್ಯ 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 ಕುಕ್ಕೆ ಸುಬ್ರಹ್ಮಣ್ಯ.